व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इतिहामुपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इतिहामुपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। अद्य किमिदं भोगः किमः संख्यापरिमाणे डति च संख्याया अवयवे तयप् उभादुदात्तो नित्यं तदस्मिन्नधिकमिति दशान्ताड्डः एतेषां सूत्राणां व्याख्यानम् अद्य भवति। पूर्वदिने यत् तदेतेभ्यः परिमाणे बतुः इति सूत्रस्य व्याख्यानं जातमासीत्। तत्र भाष्यकारेण जिज्ञासा इयम् उत्थापिता यत् परिमाणशब्दः प्रमाणशब्दस्य उभयोः एकार्थता एव विद्यते। परिच्छेदमात्रस्य बोधकत्वम् उभयोः अस्ति। पूर्वसूत्रे प्रमाणशब्दस्य कथनमस्ति। प्रमाणे द्वैसद्वजन मात्र च इति सूत्रम्। तो तस्मात् सूत्रादेव अत्रापि प्रमाणित्यस्य अनुवृत्तिः स्यात्। यत् तदेतेभ्यः वतुः इत्येव सूत्रमस्तु। परिमाणग्रहणं किमर्थम् इति प्रश्नः भाष्यकारस्य आसीत्। किमर्थं परिमाणे इत्युच्यते न प्रमाणे इति वर्तते इत्यादि रूपेण। तत्र भाष्यकारः एतस्य समाधानं कृतवान् यत् परिमाणग्रहणम् अत्र व्याप्यते यदि प्रमाणशब्दस्य अर्थः भिन्नः परिमाणशब्दस्य अर्थः भिन्नः। अत्र भाष्यकारः अत्र प्रमाणत्वेन कथयति यत् अत्र प्रमाणस्य विषये परिमाणस्य विषये सर्वत्र प्रसिद्धिरस्ति। का प्रसिद्धिरस्ति? यतो हि तत्र कोशग्रन्थेषु कथितमस्ति आयामस्तु प्रमाणं स्यात् परिमाणं तु सर्वतः। अर्थात यत्र आयाम इति विषये कथनं भवति तत्र प्रमाणशब्दस्य प्रयोगः भवति। परिमाणशब्दस्य तु सर्वत्र प्रयोगः भवति। एतद्विषये नागेशः अत्र प्रतिपादयति। यतो हि यदा भाष्यग्रन्थः भावसिद्धश्च डावतोः इति कारिका अत्र वर्तते तद्विषये अत्र कैयटः प्रतिपादयति भावसिद्धश्च इति प्रतीकमादाय तत्परिमाणस्य धान्यस्य तावत् धान्यं राशीकृतं तावत् प्रमाणमस्य कुड्यादेः तावन्मात्रं यादृग् राशीकृतस्य धान्यस्य दैर्घ्यं तादृशस्यापीत्यर्थः। एवं रूपेण अत्र अग्रे प्रतिपादयन् कथयति यत् प्रमाण इत्यस्य अनुवृत्त्या प्रमाणोपाधिकेभ्यः यदादिभ्यः वतुः विधीयते। अत्र प्रमाणोपाधिकेभ्यः
इति कैयट प्रतीकमादाय नागेशः प्रतिपादयति प्रमाण शब्देन परिच्छेदक मात्रम प्रमाणोपाधौ आयाम परिच्छेदकत्वात् उपाधौ इति सूचितवान्। सर्वतो मानोपाधौ तु यत् मात्रम इति नेष्यते इति कृत्वा एवं रूपेण एतस्य विषये कथितम्। अग्रे तावत् नागेशः प्रमाण विषये कथयति एदम् उपलक्षणम् ऊर्ध्वमानोपाधौ एवं रूपेण अत्र एतस्य विषये अत्र कथितवान्। तात्पर्यम् इदमेव यत् प्रमाण शब्दः परिमाण विशेषस्य वाचकः, परिमाण शब्दः सामान्य परिमाण वाचकः इति कृत्वा प्रमाण शब्दस्य पृथक् उल्लेखः परिमाण शब्दस्य पृथक् उल्लेखः एवं रूपेण तत्र प्रतिपादितमासीत्। किमिदं भ्यां वोघः इति सूत्र विषये काशिकाकारः वदति यत् किम शब्दात् इदं शब्दात् वतु प्रत्ययस्य क्षमतां किम शब्दात् इदं शब्दात् विहितः यः वतु प्रत्ययः तस्य वकारस्य घकारादेशः भवति। अत्र कियान् इयान् इति प्रयोगो वर्तेते। एतदेव च आदेश विधानं ज्ञापकं किमिदं भ्यां वतु प्रत्ययः भवति। यतोहि वतु प्रत्यय विधायकं यत् सूत्रं वर्तते यत् तदेतेभ्यः परिमाणे वतु। अत्र केवलं यत् शब्दस्य तत् शब्दस्य एतत् शब्दस्य एतेषां कथनं वर्तते। किम शब्दस्य इदं शब्दस्य कथनं नास्ति। तो यदा स्थानी एव नास्ति तर्हि आदेशस्य का कथा। अत्र आदेशस्तु विधीयते किंतु स्थानी एव अत्र नास्ति। घ प्रत्ययः घ इति आदेशः वतु इति स्थानी वतु प्रत्ययस्य विधानमेव न भवति। किम शब्दात् इदं शब्दात् तर्हि विधानाभावात् वतुपस्थाने घ इति आदेशः कथं स्यात् तद्व्यर्थीभूय कल्प्यते यत् किम शब्दात् इदं शब्दादपि घ प्रत्ययः भवति। एवं रूपेण एतस्य परिकल्पनम् अत्र काशिकाकारेण विहितम्। अथवा अत्र यत् तदेतेभ्यः परिमाणे वतु इति सूत्रे वतुप् इति योग विभागः क्रियते। ज्ञाप प्रातिपदिकात् इति सूत्रेण अधिकारात् अत्र ज्ञाप प्रातिपदिकात् इति तत्र अधिक्रियते। तेन यन्तात् तावन्तात् प्रातिपदिकात् अत्र वतु प्रत्ययः भवति। तत्रैव प्रातिपदिकत्वं किम शब्दस्यापि इदं शब्दस्यापि ताभ्यां यदा वतु प्रत्ययः तदा वतुपः वकारस्य स्थाने घ इति आदेशः भवति। एवं रूपेण काशिकाकारस्य आशयः वर्तते। अथवा योग विभागेन वतुपं विधाय पश्चात् वः घः विधीयते। एवं रूपेण तस्य व्याख्यानं काशिकाकारः करोति। पश्यामस्तावत् भाष्यग्रन्थे भाष्यकारः एतद्विषये किं प्रतिपादयति। भाष्यकारः कथयति पूर्वं जिज्ञासा एव वर्तते भाष्यकारस्य केन विहितस्य किमिदं भ्यां वतुपः वा घत्वम् उच्यते। अर्थात केन सूत्रेण किम शब्दात् इदं शब्दात् वतु प्रत्ययस्य विधानं भवति। तत्र वतुपः वकारस्थाने घ इति आदेशः उच्यते। किमपि सूत्रं तु पाणिना न निर्दिष्टं। यथा यत् तदेतेभ्यः परिमाणे वतु तथैव किमिदं भ्यां च इति सूत्रं भवेत्।
तेन वतुपः अनुवृत्तेः सत्त्वात् किम शब्दात् इदं शब्दादपि अत्र वतुप् प्रत्ययः स्यात् तत्र वकारस्य स्थाने घकारः इति आदेशः यदा स्यात् तदा अत्र घकारस्य विधाने कियान् यान् इति रूपसिद्धिः स्यात्। अतः तत्र भाष्यकारः वदति एतदेव ज्ञापयति आचार्यः भवति किमिदं भ्यां वतुप् इति यदयं किमिदं भ्याम् उत्तरस्य वतुपः वः घत्वं शास्ति। अत्र आचार्यः ज्ञापयति यत् एताभ्यां किमिदं भ्यां शब्दाभ्यामपि वतुप् प्रत्ययः भवति यतोहि वतुपः अभावे घ विधानं व्यर्थं स्यात् तद्व्यर्थं सति कल्पयति यत् किमिदं भ्यां वतुप् प्रत्ययः भवति। अत्र प्रश्नः भवति कथं वतुप् प्रत्ययः स्यात्, ज्ञापनात् कथं भवितुमर्हेत्। यतोहि अत्र घ विधानं व्यर्थं भवति, तो घ विधाने व्यर्थे सति अत्र घ इति प्रत्यय विधानम् अत्र एवं ज्ञापयति यत् अत्र प्रत्ययोपि भवति। तत्र इत्थं वक्तुं शक्यते यत् अत्र यत्तदेतेभ्यः परिमाणे वतुप् इति सूत्रात् वतुप् इत्यस्य अनुवृत्तिर्विधीयते तेन किमिदाभ्यां वतुपः वकारस्य घ एवं रूपेण प्रत्यय संयुगेनैव वकारस्य घकारः भवति इत्यपि कल्पयितुं शक्यते इति एकं मतं भगवतः भाष्यकारस्य। किन्तु एवं रीत्या विधाने सति तत्र सर्वत्र वकारस्य वतुपः आदेशः स्यात् आदेश इति रीत्या अत्र भाष्यकारः एतस्य अपरम पक्षं स्वीकरोति योग विभाग रूपम् अथवा योग विभाग करिष्यति इति भाष्यस्य आशयः किमिदं भ्यां वतुप् भवति अर्थात् तत्र योगद्वयं किमिदं भ्याम् इति एकः योगः बोघः इति द्वितीयः योगः। तत्र किमिदं भ्याम् इति योगे यत्तदेतेभ्यः परिमाणे वतुप् इति सूत्रात् वतुप् इत्यस्य अनुवृत्तिर्भवति तेन किम शब्दात् इदं शब्दात् परिमाणेऽर्थे वतुप् प्रत्ययः भवति इत्यर्थः सम्पद्यते। अनन्तरं वोघः इति सूत्रं तत्रापि किमिदं भ्याम् इत्यनुवर्तते तस्य अर्थः भवति किम शब्दात् इदं शब्दात् विहितः यः वतुप् प्रत्ययः तस्य वकारस्य घो इति आदेशः भवति। तो एवं रीत्या कियान् यान् एतेषां प्रयोगाणां सिद्धिः स्वयमेव स्यात्। अत्र अतिरिक्ततया वतुप् प्रत्ययस्य विधानस्य आवश्यकता नास्ति। योग विभागे नैव अत्र भवति। योग विभागस्य प्रयोजनम् इष्टसिद्ध्यर्थं भवति। योग विभाग इष्टसिद्ध्यर्थं योग विभागः इति कथनात् अस्मात् हेतोः अत्र न कश्चन दोषः। अत्र अग्रे सूत्रं वर्तते किमः संख्या परिमाणे डतिच्छ। काशिकाकारः एतस्य सूत्रस्य व्याख्यानं विदधाति यत् संख्यायाः परिमाणम् अर्थात् संख्या परिच्छेदः संख्या यत् परिच्छेदः भवति संख्या परिमाणे वर्तमानात् प्रथमान्तात् किम शब्दात् षष्ठ्यर्थे डतिः प्रत्ययः भवति। कति परिमाणम् अस्य क्षम्यतां तत्र किं परिमाणम् अस्य इति कतिः। तो किं परिमाणम् अस्य इति विग्रहे अत्र किं शब्दात् डति प्रत्ययः भवति
तेन कति इति रूपं निष्पद्यते यतो हि अत्र सूत्रे संख्या परिमाण किमः संख्या परिमाणे डति च इति चकारोऽपि कथितः वर्तते। चकारः अनुक्त समुच्चयार्थः अतः अत्र चकारेण वतु प्रत्ययस्य समुच्चयः भवति तस्माद् हेतोः पक्षे वतु प्रत्ययो भवति तेन कियान् इत्यपि रूपं सिद्ध्यति तस्य च वकारस्य घ इति आदेशः पृच्छमानत्वात् परिच्छेदोपाधिकायां संख्यायां वर्तमानात् किमः अत्र डति प्रत्ययः वतु प्रत्ययश्च का संख्या परिमाणम् येषां ब्राह्मणानाम् इति कति ब्राह्मणाः कियन्तो ब्राह्मणाः इति प्रयोगाः वर्तन्ते अथवा संख्यैव परिमाणात्मिका परिच्छेद स्वभावः गृह्यते यतो हि संख्यायाः परिच्छेद स्वभावः एव वर्तते सः परिच्छेदं विदधाति इति कृत्वा का संख्या परिमाणं येषाम् इति विग्रहेपि कियन्तः ब्राह्मणाः कति ब्राह्मणाः इति प्रयोगः भवितुम् अर्हति। एतद्विषये एकां जिज्ञासाम् अत्र प्रस्तौति काशिकाकारः सः कथयति ननु संख्या एवम् आत्मिकैव परिच्छेदस्वभावः सा किमर्थं परिमाणेन विशेष्यते। संख्या एवम् आत्मिकैव परिच्छेदस्वभावः सा स्वयमेव परिच्छेदं करोति तर्हि अत्र का संख्या परिमाणम् येषाम् अत्र परिमाणशब्दस्य कथनस्य का आवश्यकता यदि संख्या स्वयमेव परिच्छेदक स्वभाव यदा वर्तते तदा परिमाण शब्द प्रयोगं विनैव परिच्छेद ज्ञानं स्यात् पुनः अत्र किमर्थं वर्तते परिमाण ग्रहणम् अत्र विग्रह विषये अत्र प्रतिपादयति ग्रंथकारः यत्र अपरिच्छेदकत्वेन विवक्षते तत्र मा भूत् यतो हि संख्या तत्र द्विधा वर्तते यदा संख्ये वर्तते तदा तत्र अपरिच्छेदकत्वं यदा संख्यायां वर्तते तदा परिच्छेदकत्वं तो यत्र अपरिच्छेदकत्वेन संख्येयार्थे यदा वर्तते तत्रापि न स्यात् केवलं संख्यार्थे एव स्यात् इति तत्र तात्पर्यं वर्तते क्षेपे हि परिच्छेदो नास्ति का इयम् येषां संख्या दशानां एवं विषय क्षेप विषये अत्र न स्यात् इति कृत्वा अत्र परिमाणग्रहणम् आवश्यकं भवति एवं रीत्या काशिकाकारः एतत् सूत्रस्य विषये स्वीयं व्याख्यानम् उपन्यस्तवान्। अत्र भाष्यकारः प्रतिपादयति किमः संख्या परिमाणे डति च इति सूत्र विषये बहुषु इति वक्तव्यम् अर्थात बहुत्व विवक्षायां भवति एकत्व विवक्षायां द्वित्व विवक्षायां न भवति कियान् ब्राह्मणः कियन्तौ ब्राह्मणौ एवं रूपेण प्रयोगः भवति अत्र संख्या विषये बहुषिति वक्तव्य इयमाभूत् कियान् कियन्तौ प्रश्नः भवति सूत्रं तु केवलं किमः संख्या परिमाणे डति च इत्येव वर्तते भवान् कथयति बहुषु इति वक्तव्यं येन कियान् इत्यत्र कियन्तौ इत्यत्र प्रयोगः न भवेत् एवं भूतः प्रयोगः तर्हि सूत्रे बहुषु इति वक्तव्यं वा न वा वक्तव्यम् तत्तर्हि वक्तव्यम् इति भाष्यकारः कथयति। अत्र कैयटस्यापि कश्चन विचारः अत्र बहुषिति वक्तव्यम् इति प्रतीके वर्तते पश्यामस्तावत् का संख्या परिमाणमस्य वर्गस्य इति यदा वर्गावयवगत संख्या विशेष विषयः प्रश्नः तदा प्रत्ययः प्राप्नोति कति वर्गः इति तदा पंचकः इत्यादित्तरेण भाव्यम् तस्मात् तत्र प्रत्यय निवृत्तये बहुषु इति वक्तव्यम् इति भावः इत्येवं रूपेण बहुषु इति वक्तव्यम् इत्यस्य आशयं भाष्याशयम् अत्र प्रकटितवान् कैयटः। भाष्यकारः कथयति तत्तर्हि वक्तव्यम् इति प्रश्ने न वक्तव्यम्
किमिति एतत् परिप्रश्ने वर्तते। किमिति एतत् परिप्रश्ने वर्तते। परिप्रश्नः कुत्र भवति? परिप्रश्नश्च अनिर्ज्ञाते भवति। परिप्रश्नः यः भवति सः अनिर्ज्ञाते भवति, यस्य विषये ज्ञानं न भवति। अनिर्ज्ञातं कुत्र भवति? अनिर्ज्ञातं च बहुषु भवति। अनिर्ज्ञातं बहुषु, यदा बहवः भवन्ति तत्र अनिर्ज्ञातं भवति। एकः वा स्यात्, द्वौ वा स्यातां, तत्र तथा न भवति अनिर्ज्ञातत्वम्। अनिर्ज्ञातं च बहुषु भवति। द्वेकयोः पुनः निर्ज्ञातं, यत्र द्वित्वं वर्तते, यदा एकत्वं वर्तते, तत्र तु निर्ज्ञातं भवति। निर्ज्ञाते विषये प्रश्न भवत्येव नहीं। तो निर्ज्ञातत्वात् द्वयेकयोः परिप्रश्नः न भवति। परिप्रश्नाभावात् किमेव तावन्नास्ति, कुतः प्रत्ययः? तत्र किं शब्दस्य प्रयोगः एव न भवति। प्रकृतौ सत्यां प्रत्ययः, प्रकृत्यभावे कथं प्रत्ययः स्यात् इति कृत्वा अत्र बहुषु कथनस्य आवश्यकता एव नास्ति। परिप्रश्नः अनिर्ज्ञाते भवति, अनिर्ज्ञातं च बहुषु भवति इति कृत्वा स्वयमेव बहुत्वलाभः। अत्र बहुत इत्यस्य स्वयमेव लाभात् पुनः तद्विज्ञानाय तद्ग्रहणं नोचितम् इत्यर्थः इति प्रतिपादयति भाष्यकारः। अत्र यत् अत्र भाष्यग्रन्थः वर्तते, किमेतत् परिप्रश्ने वर्तते इति भाष्यात् प्रतीकमादाय अत्र कैयटः कथयति, इह अस्य इत्यधिकारात् यदीया संख्या पृच्छते तत्रैव प्रत्ययेन उत्पत्तव्यम्। तत्र यदा वर्गावयवगत संख्या विशेष प्रश्नः तदा अवयवेषु एव प्रत्ययेन भाव्यम्, न तु व्यवहित संख्या संबंधे वर्गे। ततः कति गावः अस्मिन् वर्गे इति प्रश्नः भवति। कति गावः अयं वर्गः इति वा संघ संघिनोः अभेद विवक्षायाम् एवं बहुताः प्रश्नाः भवन्ति। किन्तु कियान् इति तु परिमाणोपाधौ प्रकृत्यर्थे प्रयुज्यते। संख्या प्रश्ने तु कियन्तः इति बहुवचनान्तस्य प्रयोगः भवति। अतः स्वतः एव बहुत्वलाभात् अत्र बहुत्वग्रहणस्य आवश्यकता नास्ति इति प्रतिपादितवान् भाष्यकारः। भाष्यग्रन्थस्यैव तथैव अनुमोदनम् अत्र कैयटः नागेशश्च कृतवन्तौ। अग्रे सूत्रं वर्तते संख्याया अवयवे तयप्। संख्याया अवयवे तयपि इस सूत्र विषये प्रतिपादयति तावत् काशिकाकारः स कथयति, अत्र यतोहि एतस्मिन् सूत्रे तदस्य इत्यस्यापि अनुवृत्तिर्भवति। तदस्य संजातं तारकादिभ्यः इति सूत्रात् तदस्य एतस्य अनुवृत्तिरत्रापि भवति। तो संख्याय अवयवे वर्तमानाय तो अवयवे वर्तमानायाः संख्यायाः अस्य इत्यर्थ इति षष्ठ्यर्थे तय प्रत्ययः भवति। अत्र अवयवावयवैनः संबन्धिनः इति सामर्थ्यात् अवयवी अत्र प्रत्यार्थो विज्ञायते। पंच अवयवाः अस्य इति विग्रहे पंच शब्देन तय प्रत्यय कृते सति पंचतयम् एवमेव दश अवयवाः अस्य इति दशतयम्, चत्वारः अवयवाः अस्य इति चतुष्टयम् एवं रूपेण भवति। अत्र चतुष्टय इत्यपि प्रयोगः
दृश्यते एवं रूपेण यतो हि अत्र ङि प्रत्ययस्य कृते सति टिड्ढाणे इति सूत्रेण। तो इत्थम् एतस्य सूत्रस्य व्याख्यानं काशिकाकारेण विहितम्। अत्र भाष्यकारः एतस्य सूत्रस्य विषये प्रतिपादनं विदधाति। यह कस्मान् न भवति बहवः अवयवाः अस्याः संख्यायाः। यदा संख्यावाचिनः शब्दात् अवयवार्थे तय प्रत्ययः भवति तो यह कश्चन संख्यावाची शब्दः। तो बहवः अवयवाः अस्याः संख्यायाः, अस्याः संख्या अर्थात 10 संख्यायाः बहवः अवयवाः एवं रूपेण विग्रहे सति अत्र कथं न भवति प्रत्ययः तय प्रत्ययः। उच्यते अवयवे या संख्या इत्युच्यते। अवयवे या संख्या, अवयवे विद्यमाना या संख्या तस्मात् भवति। न च काचित् संख्या अस्ति यस्य बहुशब्दः अवयवः भवति। एवं भूता कश्चन काचन एवं भूता कश्चन एवं भूता संख्यावाचकः शब्दः नास्ति। यत्र बहुशब्दः तत्र अवयवरूपेण प्रयुज्यते। ननु च इयम् अस्ति संख्या, ननु च इयम् अस्ति संख्या इत्येव। संख्या एवं भूता वर्तते। उच्यते नैषा संख्या संज्ञा एषा। एतस्य संख्या संज्ञा एव नास्ति। अत्रापि नैषा संख्या संज्ञा एषा। यदा इत्थम् उक्तं ननु चेयम् अस्ति संख्या इत्येव, अर्थात बहुशब्दाः बहुगणवतुडति संख्या इति सूत्रेण एतस्य संख्या संज्ञा भवति। तद्विषये उच्यते नैषा संख्या, अर्थात एषा संख्या एतस्य वाचिका नास्ति अपितु एतस्य संज्ञा वर्तते। अतएव अत्र प्रतिपादयति अत्र कैयटः संख्या इत्येवेति इति विषये। संख्येत्येव संख्या शब्दवाच्या संख्या अवयवनी इत्यर्थः। तो या संख्या अवयवी वाचिनी वर्तते तत्र प्रयोगः भवति। संख्या शब्देन संख्या विशेषः नाभिधीयते। कथम एकत्वादीनां संख्यात्वजातयुक्तानां संख्या इत्येषा संज्ञा वर्तते। तत्र संख्या शब्द प्रतिपाद्यस्य सामान्य विशेषस्य अवयवित्वात् अवयवित्वात् संभवः। तत्र अवयवित्वं न वास्ति, अवयवत्वं वर्तते। अतः तत्र संख्यायाः अवयवः अस्त्येव नहि। बहुतयं यूथम इत्येतत् अवयवायुभेद विवक्षायां तथा भवति। बहुतयं रूपम् एतत् चित्रस्य रूपस्य अत्रापि अवयवित्व विवक्षायां प्रयोगः भवति। यदा तु रूप सामान्यं विवक्षते शुक्लादि विशेष विषयं तदा सामान्य विशेषयोः अवयविभावाभावात् तादृशः प्रयोगः न भवति। तात्पर्यं किमस्ति? यतो हि अवयववाची शब्दः तत्र अभेद विवक्षा तत्रैव भवति यदा अवयववाची शब्दोऽपि अवयविनं कथयति। यदा अत्र कश्चिन् वर्तते कुब्जः पुरुषः। कुब्जः पुरुषः इत्युक्ते एवं खञ्जः पुरुषः इत्युक्ते अत्र खञ्ज शब्दः केवलं खञ्ज तत्र स्वरूपस्य वाचकः नास्ति अपितु खञ्ज स्वरूप विशिष्ट अंग विशेषस्य वाचकः भवति। तो खञ्जः पादः अस्य पुरुषस्य असौ पुरुषः खञ्जः इति तत्र उच्यते। एवमेव शुक्लः पटः इत्युच्यते। शुक्लः गुणः अस्ति अस्मिन्
इति शुक्लः अर्ष आदि व्यवाचि इति अच् प्रत्ययं विधाय अत्र शुक्लः पटः इति उच्यते। अन्यथा पटस्य शुक्लम् इति तत्र प्रयोगः भवति अवेद तत्र। एवं तदा रूपवाची यदा शुक्लशब्दः भवति तदा पटस्य शुक्लम् इति स्यात्। यदा तत्र अवयवीवाची भवति अवयव किं न तत्र गुणीवाची भवति यतो शुक्लशब्दः गुणवाचकः तर्हि यदा तत्र गुणाश्रये द्रव्ये अवयव वक्तव्यम्। इहमाभूत् पंच अवयवाः दश अवयवाः अत्र न भवेत्। अविधाने अवयविनी प्रत्यय अर्थात अवयविनां प्रकृतिं कृत्वा तस्मात् प्रत्ययः इत्तात्पर्यम्। अथ अवयवैनी इत्युच्यमाने अवयवस्वामिनी कसमान् न भवति। यदा अवयविनी इत्युच्यमाने यः अवयवस्वामी वर्तते तस्मात् प्रत्ययः कथं न भवति। पंच पश्ववयवः देवदत्तस्य, तो पंच पशवः अवयवाः देवदत्तस्य, तो पंच पश्ववयवा देवदत्तस्य इति एवं रूपेण अत्र प्रयोग कथं न भवति। उच्यते अवयव शब्दः अयं गुणशब्दः अस्य इति च वर्तते। तेन यं प्रति अवयवः गुणः तस्मिन् अवयविनी प्रत्ययेन भवितव्यम्। प्रश्नः भवति कंच प्रति अवयवः गुणः भवति, तो तत्र अवयवः गुणानाम् अप्रधानः। कं प्रति भवति, समुदायं प्रति भवति। यद्येव अवयविनित्यपि न वक्तव्यम्, यद्येवं यतो हि अवयवेन समुदायस्य गुणी समुदायः एव गृह्यते, तर्हि अत्र पृथक्तया अवयविनी इत्यपि कथनस्य आवश्यकता नास्ति। तर्हि प्रश्नः भवति अवयवेषु कसमान् न भवति, तदा उच्यते अस्य इति वर्तते। अर्थात पंच परिमाणम अस्य, तो अस्य इत्युक्ते अवयवैनः ज्ञानं भवति स्वतः एव। अतः अवयवात् तत्र प्रत्ययोत्पत्तिर्न भवति। एवं रूपेण अत्र भाष्यकारः एतस्य प्रतिपादनं करोति। अग्रे तावत् सूत्रं वर्तते उभादुदात्तो नित्यम्। उभादुदात्तो नित्यम् इति सूत्रविषये अत्र काशिकाकारः प्रतिपादयति। उभशब्दात् परस्य तयपः नित्यम् अयजादेशो भवति स च उदात्तः वचन सामर्थ्यात् आदेः उदात्तत्वं विज्ञायते। अर्थात उभादुदात्तो नित्यम् इति सूत्रात् प्राक् द्वित्रिभ्यां तयस्यायजवा इति सूत्रं वर्तते। तच्च सूत्रं द्विशब्दात् त्रिशब्दात् विहिता यः तय प्रत्ययः तस्य स्थाने विकल्पेन अयच इति आदेशं विदधाति। तस्मात् एव अत्र अयच इत्यस्य अनुवृत्तिर् अत्र भवति। नित्यमिति ग्रहणात् तत्र वा इति नानुवर्तते। तस्माद्धेतु उपशब्दात् परस्य तयपः नित्यम् अयच इति आदेशः भवति, स च आदेशः उदात्तः भवति। तो वचन सामर्थ्यात् अत्र उदात्तत्वं कस्य स्यात्, यतो हि अयच इति आदेशः भवति। तो अयच इत्यस्य चित्वात् स्वयमेव अत्र अन्तोदात्तता स्यात्। तर्हि उभादुदात्तो नित्यम् इत्यत्र सामान्यतया अन्तोदात्तः भवति इति ज्ञानं जायते। तर्हि उदात्त ग्रहणस्य आवश्यकता का। चितः इति सूत्रेण स्वयमेव अन्तोदात्तत्वस्य सत्पात्। तदा उच्यते उभादुदात्तो नित्यम् इति सूत्रे यद् उदात्त ग्रहणं पृथक्तया कृतं वर्तते तेन ज्ञायते अत्र उदात्तता अन्त्यस्य स्वरस्य नास्ति अपितु आदेः वर्तते।
इति रीत्यात्र वचन सामर्थ्यात् आदेः उदात्तत्वं विज्ञायते इति काशिकाकारः अत्र प्रतिपादितवान्। उभशब्दः यदा लौकिकी संख्या ततः पूर्वेणैव विहितस्य तयपः आदेश विनार्थं वचनम् अथो न संख्या ततो यो विभागेन तयपं विधाय तस्य नित्यम् अयादेशः विधीयते उभयो मणिः उभये देव मनुष्याः। किं तात्पर्यम् एतस्य काशिका ग्रन्थस्य? यतो हि तयप विधायकं यत् सूत्रं वर्तते संख्याया अवयवे तयप, एतत् सूत्रं संख्यावाचकात् शब्दात् तयप प्रत्ययं विदधाति। उभशब्दस्य विषये अत्र परिकल्पना एवं वर्तते यत् उभशब्दः अयं संख्यावाचकः। यदा संख्यावाचकः तदा तु संख्यावयवतैव इति सूत्रेण तय प्रत्ययः स्वयमेव सिद्ध्यति। तदा इदं सूत्रं केवलं नित्यम् अयजादेश विधानाय एव वर्तते। किन्तु यदा एवमस्ति अयम् उभशब्दः अत्र संख्यावाची नास्ति, एवं तत्र अस्याम् अवस्थायाम् उभशब्दात् तय प्रत्ययः न भवितुमर्हति। अतः अत्र योग विभागः करणीयः। उभादुदात्तः इति एकः योगः, नित्यम् इति अपरः योगः। तो संख्यावाचक उभशब्दात् अत्र तय प्रत्ययः भवति, सचोदात्तः भवति। अनन्तरं नित्यम् इति अत्र द्वित्रिभ्यां तस्य आयजवा इत्यत्र आयच् इति प्रत्ययस्य अनुवर्तनं भवति। तेन उभात् विहितः यः उदात्तः तयप् तस्य स्थाने अयच् भवति। अत्र अयच् यद्यपि अयच् प्रत्यान्तत्वात् उभय शब्दः अन्तोदात्तः चितैति सूत्रेण भवितुमर्हति, किन्तु अत्र उदात्तत्व आद्युदात्तत्वस्यापि अत्र आद्युदात्त गुण विशिष्ट तयपः स्थाने तत्र स्थाने भावेन तादृश गुण विशिष्टः एव अत्र अयच् स्यात्। अनया रीत्या तथा विधानमपि भवितुमर्हति। तेन उभयो मणिः उभयो देवमनुष्याः इत्येवं भूताः एतस्य सूत्रस्य प्रयोगाः अत्र कथिताः वर्तन्ते। तो इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण विहितं। भाष्यकारः अत्र कीदृशं विचारं विदधाति तावत् पश्यामः। उभादुदात्तो नित्यम् इति सूत्रविषये पूर्वं कैयटः कथयति। उभयो मणिः इति अवयिनः अवयद्वित्वनिमित्तः व्यपदेशः। उभयो मणिः इत्यत्र अवयिनः उभयद्वित्वनिमित्तः अर्थात् द्वित्वविशिष्टा मणिः एवं विशिष्टः मणिः इत्येव रूपेण व्यवहाराय एतादृशः व्यपदेशः वर्तते। उभौ पीतलोहितौ अवयवौ यस्य स उभयः। उभौ पीतलोहितौ अवयवौ यस्य सः उभयः मणिः इत्यर्थः। उभये देवमनुष्या इत्यत्र वर्गद्वयापेक्षम् अतिरोहित भेदानां वर्गिणाम् अभिधानम्। उभये देवमनुष्या इत्यत्र वर्गद्वयापेक्षम् अतिरोहित भेदानाम् अतिरोहित भेदानाम् अत्र तिरोहितत्वाभावः वर्तते। तो अतिरोहित भेदानां वर्गिणाम् अभिधानं, वर्गिणाम् अर्थात् वर्गविशेषणाम् अभिधानं कथनं भवति। तो इत्थं कैयटः एतस्य सूत्रस्य विषये स्वीयं विचारं प्रस्तौति। प्रश्नः भवति अत्र सूत्रे एव किमर्थम् उदात्तः इत्युच्यते। उदात्त कथनस्य का आवश्यकता? उत्तरं भवति उदात्तः यथा स्यात्। उदात्तः स्यात् एतदर्थम् उदात्तग्रहणं वर्तते। प्रश्नः भवति नैतदस्ति प्रयोजनं प्रत्ययस्वरेणापि एषः स्वरः सिद्धः। यतो हि अयच् इति तत्र चित् वर्तते। चिता हि सूत्राणां तु उदात्तता स्वयमेव सिद्धः भवति। तो प्रत्ययस्वरेणैव अत्र उदात्तता सिद्धा। किमर्थम् अत्र
उदात्तग्रहणं वर्तते इत्युच्यते न सिद्ध्यति। चितः अन्तः उदात्तः भवति, अन्तोदात्तत्वं प्रसज्येते। इष्यते किम्? आद्युदात्तत्वम् इष्यते। अस्माद् हेतोः अत्र उदात्तग्रहणं कृतं वर्तते। अथ उदात्त इत्युच्यमाने कुत एतत् आदेः उदात्तं भविष्यत् न पुनः अन्त्यस्य? प्रश्नः भवति। यद् भवतु नाम उदात्तः इति ग्रहणं क्रियते भवता, किन्तु उदात्तग्रहणेन प्रत्ययस्य आदिः उदात्तः स्यात्, मध्यः वा उदात्तः स्यात्, अन्त्यो वा उदात्तः स्यात्। अत्र किम्? अत्र विनिगमकं वर्तते। द उच्यते उदात्तवचनसामर्थ्यात् यस्य अप्राप्तः स्वरः तस्य भविष्यति। उदात्तग्रहण सामर्थ्यात् यस्य उदात्तः स्वरः प्राप्तः नास्ति। तो कस्य उदात्तः स्वरः प्राप्तः नास्ति? आदेः, अन्त्यस्य तु वर्तते एव। यतो हि स्वरद्वयम् अयचित्यत्र अयचित्यत्र अ इति यकार घटकः अकार इति। किन्तु अत्र यस्य अप्राप्तः, कस्य अप्राप्तः? अन्त्यस्य तु चितः इति सूत्रेण उदात्तता प्राप्ता, किन्तु आदेः उदात्तता नैव प्राप्ता। अतः यस्य अप्राप्तः स्वरः तस्य भविष्यति। कस्य अप्राप्तः? आदेः अप्राप्तः, अन्तस्य तु पुनः चित् स्वरेणैव सिद्धम्। तो एवं रीत्या अत्र वस्तुतः अनेन सूत्रेण कार्यद्वयं विधीयते, अयच प्रत्ययः विधीयते, अथ च अत्र उदात्तता आद्युदात्तता अपि विधीयते। तो एवं रीत्या एतत् सूत्रस्य व्याख्यानं जायते। अग्रे सूत्रं वर्तते तदस्मिन् नधिकमिति दशान्ताड्डः। एतस्य सूत्रस्य विषये काशिकाकारः प्रतिपादयति। तत् इति प्रथमासमर्थम्, तत् इति प्रथमासमर्थम् अर्थात प्रथमान्तम्। अस्मिन् इति सप्तम्यर्थे दशान्तात् प्रातिपदिकात् डः प्रत्ययः भवति। यत् तत् प्रथमासमर्थम् अधिकं चेत् तत् भवति। यत् तत् प्रथमासमर्थम् अधिकं चेत् तत् भवति इति करणः ततश्चेद् विवक्षा इति करणः ततश्चेद् विवक्षा इति विषये वर्तते। अत्र प्रयोगः भवति एकादश अधिका संख्या अस्मिन्, एकादश अधिका संख्या अस्मिन् शते इति एकादशं शतम्। एवं रूपेण व्यवहारः एतस्य वर्तते। अत्र एकादश इति शब्दः अत्र प्रथमान्तः। एकादश अधिकाः संख्याः अस्मिन् समुदाय शते, शत समुदाय यथा शते इति शत संख्या विषये तादृशं शतम् एकादशं शतम् इति वर्तते प्रयोगः। एकादशं सहस्रं, द्वादशं शतं, द्वादशं सहस्रम् एवं भूताः प्रयोगाः भवन्ति। अत्र एकादशं शतम्, एकादशं सहस्रं, द्वादशं शतं, द्वादशसहस्रम् इति प्रयोगः कथं भवन्ति? अत्र उच्यते यत् अत्र एकादश अधिका संख्या अस्मिन् इति विग्रहे अत्र दशान्त शब्दः भवति। एकादश शब्दः, द्वादश शब्दः, त्रयोदश शब्दः, चतुर्दश शब्दः, अर्थात एकादश इति शब्दम् आदाय अत्र ऊन तत्र नव दशन इति शब्दं यावत्
यतो नवदशं शब्दे ऊन एकोनविंशतिः ऊनविंशतिः इत्य प्रयोगः भवति। अत्र नवदश इत्यपि भवति। नवदश इति संख्या अस्य, अष्टादश संख्या यस्य, सप्तदश संख्या अस्य एवं षोडश संख्या अस्य, पंचदश संख्या अस्य आदि। तो एवं रूपेण दशांत शब्दाः एते प्रातिपदिकसंज्ञकाः वर्तन्ते। तेभ्यः अत्र यदा अत्र प्रत्ययः भवति ड प्रत्ययः, एकादशं शतम् अस्य, दशम एवं रूपेण एकादशम पराक्रमम् अस्य इत्यादि विग्रहेषु सत्सु अत्र एकादश शब्दात् अत्र एकादशं शब्दात् ड प्रत्यये सति एकादशं शतम् एवमेव द्वादश शब्दात् अत्र तत्र ड प्रत्यये कृते सति द्वादशं शतं, द्वादशं सहस्रम् एवं भूता प्रयोगः भवति। दशन्तादिति किं? दशान्त शब्दो तत्र भवेत्। पञ्चाधिका अस्मिन् शते अत्र पञ्चाशत् इति वर्तते, पञ्चशत् इति। अत्र अन्तर्ग्रहणं किं? दशाधिका अस्मिन् शते। तो एवं भूते प्रयोगे अत्र दशांत शब्दः यत्र भवति तत्रैव कार्यं भवति, अन्यत्र न भवति। प्रत्ययार्थेन च समानजातीये प्रकृत्यर्थे सति प्रत्ययः इष्यते। एकादश कारशापणः अधिकाः अस्मिन् कारशापण शते एकादशं कारशापण शतम् अत्र प्रयोगः भवति। इतो प्रत्यार्थ समानजाति प्रकृत्यर्थे सति प्रत्ययः इष्यते। इह तु न भवति। एकादश मासाः अधिकाः अस्मिन् कारशापण शते एवं यह न भवति। सहस्रशत योश्चेष्यते अत्र सहस्रशः शत शब्दात् कार्यं भवति। यह न भवति। एकादशाधिका अस्याम् इति अधिकम्। एवं अग्रे तावत् विचारः भवति। इति करणः विवक्षार्थः इत्युक्तम्। ततः इदं सर्वं लभ्यते तदस्मिन्नधिकम् इति। अत्र इति करणविषये चिन्तनमस्ति। कथम् एकादशं शतसहस्रम् इति कथं भवति? उच्यते शतानां सहस्रं वा शतम् इति शतसहस्रम् एवं रूपेण तत्र समासः। तत्र शतसहस्रयोः अत्र समासः भवति। अधिके समानजाता विष्टं शतसहस्रयोः यस्य संख्या तदाधिके डः कर्तव्यः मतो मम इति एषा कारिका अत्र निर्दिष्टा वर्तते भाष्यग्रन्थस्था। यत्र समानजातौ सहस्रशयोः अधिके यत्र इष्टम्, यत्र समानजातौ विषये अधिकं, तो एवं यस्य संख्या तदाधिके अत्र डः प्रत्ययः कर्तव्यः, अन्यत्र न कर्तव्यः। अत्र एतद् विषये भाष्यकारः प्रतिपादयति। ईकस्मान् न भवति एकादश मासाः अधिकाः अस्मिन् कारशापणशते। उच्यते अधिके समानजातौ अधिकः इष्यते। ईकस्मान् न भवति एकादश कारशापणः अधिका अस्यां कारशापण 30। अत्र उच्यते इष्टं शतसहस्रयोः, शतसहस्रयोः अधिकः इष्यते, अन्यत्र न इष्यते। अथ ये एकादशं शतसहस्रं कस्याधिके अत्र भवितव्यम्? तत्र एकादशं शतसहस्रम् इति कस्याधिके भवितव्यम्? यस्य संख्या तदाधिके डः कर्तव्यो मतो मम। अत्रापि उच्यते यस्य संख्या
तदाधिक्ये यस्य संख्या, अर्थात तदाधिक्ये यः शब्दः संख्यावाचकत्वेन अभिमतः वर्तते तत्र डः कर्तव्यः भवति। अत्र भाष्यकारः कथयति यदि तावश्शतानि संख्यायन्ते शताधिक्ये भवितव्यम् अथ सहस्राणि संख्यायन्ते सहस्राधिक्ये भवितव्यम् इति तात्पर्यं भवति। ड विधाने परिमाण शब्दानाम् आधिक्यस्य अधिकरणाभावात् अनिर्देशात्। ड प्रत्यय विधाने परिमाण शब्दानाम् आधिक्यस्य अपरिमाणाभावात्। तत्र परिमाणवाचिनः वाचिनः ये शब्दाः सन्ति तत्र आधिक्यस्य अधिकरणाभावात्, आधिक्यस्य ते अधिकरणः न भवितुमर्हन्ति, अधिकरणत्वेन तेषां स्वरूपं न भवति। ये कथम् अनिर्देशः, तथा निर्देशः नास्ति। अनिर्देशः इत्यस्य किं तात्पर्यम्? अगमकः निर्देशो अनिर्देशः, अर्थात् सः ज्ञापकः निर्देशः नास्ति, तत्र तात्पर्यमस्ति। तो एवं अत्र भाष्यकारः एतस्य विषये व्याख्यानं कुर्वन् अग्रे कथयति डविधाने परिमाण शब्दानाम् आधिक्यस्य अधिकरणाभावात् अनिर्देशः अगमकः निर्देशः अनिर्देशः नहि एकादशानां शतम् अधिकरणं भवितुमर्हति। उच्यते सिद्धं तु पंचमी निर्देशात्। सिद्धमेतत्। कथं सिद्धमेतत्? पंचमी निर्देशः। एवं अत्र यदा अत्र कथयति अगमकः निर्देशः अनिर्देशः नहि एकादशानां शतम् अधिकरण सिद्धं पंचमी निर्देशात् सिद्धमेतत्। कथं सिद्धमेतत्? पंचमी निर्देशः। तस्मात् अत्र उच्यते कथं पंचमी निर्देशः कर्तव्यः तत् अस्मात् अधिकमिति उच्यते। यस्मादधिकम् इति निपातनात् बुद्धि परिकल्पितापायाश्रयात् वा अत्र पंचमी तस्मादधिकम् इत्यत्र सूत्रे कृता वर्तते। स तर्हि पंचमी निर्देशः करणीयः वा न वा करणीयः उच्यते न करणीयः। यद्यपि तावत् वैषयिके व्यापके वा अधिकरणत्वे सम्भवः नास्ति तथापि औपश्लेषिकम् अधिकरणं विज्ञास्यते। एकादशकार्षणापौपश्लिष्टाः अस्मिन् शते तदा एकादशं शतम् एव रूपेण प्रयोगः भवति। तो अधिके समान जातौ इष्टं शतसहस्रयोः यस्य संख्या तदाधिक्ये डः कर्तव्यो मतो मम इति प्रश्नः वर्तते। तत्र तो एवं एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण अत्र विहितं। यद्यपि अत्र कैयटानामपि कैयटस्य अथ च नागेशस्य व्याख्यानं वर्तते। तद्विषये वयं श्वः एतस्मिन् विषये तत्र प्रतिपादयिता स्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।